व्याख्या मुद्रां करसरसिजे पुस्तकं शंखचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुंडरीके निषण्णः अम्लानश्रीरमृतविशदैरंशभिप्लावयन्माम् आविर्भूयाद्धनकमहिमा मानसे वागधीशः कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविंदाय नमो नमः। संस्कृतशौर्यम् इति आमुःपटले सम्बद्धाः समेऽपि विद्वांसः समेपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यमिति आमुःपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते तस्मिन् महाभाष्यव्याख्याने। साम्प्रतं महाभाष्यस्य चतुर्थाध्यायस्य प्रथमपादस्य विचारः प्रचलति, तत्रापि एको गोत्रे इति सूत्रस्य विचारः प्रचलति। एको गोत्रे इति सूत्रम यथा पूर्वमेव प्रभाष्य दृष्ट किंचित विचारादिकं जातम् आसीत्, किंतु अवशिष्टम् आसीत् तत्र काशिका व्याख्यानम् इति कृत्वा काशिका व्याख्यानम् साम्प्रतम् उच्यते। एको गोत्र इत्यत्र एक शब्दः अयम् अन्य प्रधान असहाय संख्या अप्रथमा समान साधारण वर्तते, अतः अन्यार्थे अपि एतस्य प्रसिद्धिः वर्तते, यथा तत्र एकान्याभ्याम समर्थाभ्याम इत्युक्तमस्ति। अजामेका रक्षत्योर्जमेका इत्यत्रापि तथा उक्तमस्ति। एवमत्र कीदृशः एक शब्दः गृहीतः स्यात् इत्युक्ते अत्र संख्यावाचकः प्रथमवचनं वा गृहीतुं शक्यते, यतेहि अन्य अर्थः अत्र संभवः नास्ति। गोत्र इति शब्दः पारिभाषिक शब्दः वर्तते। कृत्रिमाकृत्रिमोः कृत्रिमेकारसमप्रत्ययात् अत्र पत्याधिकारे ये प्रत्ययः तेषामेव ग्रहणं भवति। एतस्य सूत्रस्य विषये तत्र काशिकाकारः लिखति अपत्यं पौत्रप्रभृतिगोत्रम्, अर्थात् पौत्रप्रभृति यत्किमपि अपत्यं भवति तद्गोत्रं वर्तते। तस्मिन् विवक्षिते भेदेन प्रति अपत्यं प्रत्ययसूत्पत्तिप्रसङ्गे तत्र नियमः भवति, गोत्रे एक एव प्रत्ययः भवति, अर्थात् इदं सूत्रं नियमसूत्रं वर्तते। सर्वे अपत्येन युज्यन्ते, अपतनात् अपत्यं, योऽपि व्यवहितेन जनितः सोऽपि प्रथमप्रकृतेः अपत्यम् एव भवति। गर्गस्य अपत्यं गार्गिः, गार्गे अपत्यं गार्ग्यः, तत्पुत्रः गार्ग्यः, सर्वस्मिन् व्यवहित जनति जनितेऽपि गोत्रापत्ये गर्गशब्दात् यये भवति इति नियम्यते। अर्थात् गर्गस्य अनन्तरापत्यं तत्र गार्गिः भवति, अत ईत सूत्रेण ये प्रत्यय कृते सति। किन्तु गार्गेः अपत्यं यदा उच्यते गर्गस्य तत्र गोत्रापत्यं भवति इति कृत्वा अत्र गर्गादिभ्यो य इति सूत्रेण य प्रत्ययः। गार्ग्यस्य पुत्रः अपि गार्ग्यः एव भवति, अन्यः न भवितुमर्हति। सर्वस्मिन् व्यवहिते जनिते गोत्रापत्ये गर्गशब्दात् यैव प्रत्ययः भवति इति एतस्य नियमः अनेन क्रियते। अथवा गोत्रापत्रे विवक्षते एक एव शब्दः प्रथमा प्रकृतिः प्रत्ययम् उत्पादयति, प्रकृति अर्थात् प्रकृतिः नियम्यते, गार्ग्यः नाडायनः एवं रूपेण एकः एव प्रकृतिः गृह्यते इति एकः, तत्र एकः एव प्रत्ययः भवति इति एकः, अर्थात् प्रत्ययनियमः प्रकृतिनियमः इति नियमद्वयस्य परिकल्पनमत्र काशिकाकारेण अत्र व्याख्यातम्। अग्रे तावत् भाष्यदृशा यादृशः विचारः पूर्वम् आसीत् यत् एतत्सूत्रस्य का आवश्यकता वर्तते,
एतद् विषये किमर्थम् इदमुच्यते इति भाष्यग्रन्थः वर्तते। तात्पर्यम् इदम् अस्ति, क्रियमाणेपि तत्र सूत्रद्वये यत् इष्टं सर्वं वर्तते तत् न सिद्ध्यति, अतः ये पौत्र प्रभृतौ अपत्ये व्युक्षते मूल प्रकृतेः गर्गादेः एव प्रत्ययः इष्यते, न तु अनन्तरापत्यवाचिनः गार्गिप्रभृतेः भवति। अर्थात् गर्गस्य अनन्तरापत्यम् इत्युक्ते अति ईय सूत्रेण ईय प्रत्ययः भवति, गर्गादिभ्यो य इति न भवति। नापि गोत्रप्रत्ययान्तात् गार्ग्यप्रभृतेः एवं गोत्रप्रत्ययान्तात् गार्गशब्दादपि तन्न भवति। यूनिति गोत्रप्रत्ययान्त तत्र इष्यते यथा अत्र योश्य की सूत्रेण फट प्रत्यय हो। अत्र मूल प्रकृति अनंतर युवभ्य अर्थात तत्र युव युवापत्यम विहाय अन्यत्र मूल प्रकृते ग्रहणम भवति। स्त्रियां तो युव कार्यम निश्यते अपि तो गोत्र कार्यम भवति। एतत् सर्वं एषत्मा सूत्र द्वयाद् यथा न सिद्धे तथा क्रमेण अत्र अग्रे विवेचनं भवति। अत्र भाष्यकारः कथयति पदयिता उत्पादयितारं प्रति अपत्ययोगात् तस्य च विवक्षितत्वात् एकवचनं गोत्रे। गोत्रे यद् एकवचनं कृतं वर्तते तस्य विषये उच्यते उत्पादयिता उत्पादयिता पत्येन उच्यते। उत्पादयिता उत्पादयिता अपत्येन उच्यते। कदम उच्यते तस्य च विवक्षितत्वात् उत्पादयितुः च अभिसंबंधः विवक्षितः। यः उत्पादयिता वर्धते पित्रादिकं सच अभिसंबंधः विवक्षितः वर्धते। उत्पादाय उत्पादयितारं प्रति अपत्ययोगात् तस्य च अभिसंबंधस्य विवक्षितत्वात् उत्पादयितुः उत्पादयितुः अपत्याविधाने अनेकः प्रत्ययः अत्र प्राप्नोति। यदा अनन्तरापत्ये भिन्ना प्रत्यया गोत्रापत्ये भिन्ना प्रत्यय अनन्तरं पुनः गोत्रापत्ये भिन्ना प्रत्यय गोत्रे यथा गार्ग्यस्य गोत्रापत्यं किं स्यात्। गर्गस्य गोत्रापत्यं गार्ग्यः, गार्ग्यस्य गोत्रं पत्रं कः भवेत्, पुनः तस्य अपत्यः अपत्यं किं भवेत्, कः प्रत्ययाभ्यास का च प्रकृतिः स्यात् इति विषये तत्र प्रश्नः भवति। तस्मिन् विषये अत्र कथयति पादयितारं प्रति अपत्ययोगात् तस्य च अभिसम्बन्धविवक्षितत्वात् उत्पादयितुः उत्पादयितुः अपत्याभिधाने अनेकः प्रत्ययः प्राप्नोति। अर्थात् वारं वारं तत्र गोत्रापत्यार्थे तत्र भिन्न भिन्न प्रत्ययः अत्र प्राप्नोति। इष्यते च एक एव प्रत्ययः स्यात्, किन्तु एकः प्रत्ययः कथं भवितुम् अर्हेत् यावत् किमपि वचनादिकं न भवति, तच्च अन्तरेण यत्नं न सिद्ध्यति इति एकवचनं गोत्रे अत्र कृतं वर्तते। एवमर्थम् एको गोत्रे इति सूत्रमपि अत्र कथितं वर्तते। एतस्य भाष्यग्रन्थस्य व्याख्यानं कुर्वन् कैयटः किं प्रतिपादयति तावद् वयं विचारयामः। यतोहि कैयटस्य विचारः अतीव शोभनः भवति। क्वचित् यत्र विशेषतया व्याख्यानं भवति तत् उद्योतकारस्य व्याख्यानम् अतीव तत्र तर्कसङ्गतं भवति इति वयं विचारयामः। पार्थिककारः प्रयोजनं तावत् आद्यस्य सूत्रस्य कथयितुमाह। आद्यसूत्र नाम एतस्मात् सूत्रात् यत् पूर्वं सूत्रं वर्तते तत् सूत्रमस्ति तावत् तस्यापत्यम् इति सूत्रम्। तस्मिन् विषये अत्र उच्यते प्रतिशब्दः लक्षणे वाक्यकारेण प्रयुक्तः। प्रतिशब्दः अत्र उत्पादयितारं प्रति अपत्य योगात् इत्यतः प्रतिशब्दः प्रयुक्तः वर्तते। प्रतिशब्दः लक्षणे अर्थे वर्तते। इत्थं भूताख्यान
अनेन तत्र लक्षणेत्थं भूतख्यान भाग वीप्सा प्रतिपर्यनवः इत्यत्र सूत्रे प्रतिशब्दस्य अत्र लक्षणार्थे गम्ये अत्र कर्मचनीय संज्ञा भवति कर्मचनीय युक्ते द्वितीय इति सूत्रेण अत्र द्वितीया भवति उत्पादयितारं प्रति एवं एवं लक्षणे अत्र वर्तते प्रतिशब्दः अत्र उत्पादयित्री सामान्य विक्षायां च द्विवचनम् अत्र न कृतं वर्तते अन्यथा उत्पादयितारं उत्पादयितारं प्रति अत्र वचन तत्र द्विवचनं करणीयं स्यात् उत्पादयित्री सामान्य विक्षायां च द्विवचनम् अत्र न कृतं अस्ति भाष्यकारणे तु भेद विक्षायां बीप्साम् आश्रित्य द्विवचनं कृतं यद्य द्विवचनं करणीयम् आसीत् उत्पादयितारं प्रत्यपत्ययोगात् किन्तु अत्र भाष्यकार किं कथितवान् उत्पादयिता उत्पादयिता अपत्येन उच्यते तस्य विवक्षितात् उत्पादयित चाभि संबंधात् उत्पादयितारं प्रति अत्र उत्पादयितुः उत्पादयितुः इत्यत्र उत्पादयिता उत्पादयिता इत्यत्र भाष्यकारेण अत्र बीसामाश्रित द्विवचनं कृतम् अत्र वर्तते अपत्य योगात इत्यस्य अपत्यस्य योगः इति कर्तृषष्ठी समासः प्रतिशब्द योग विवक्षा कृतनिकृत द्वितीयदिन द्वितीयान् दृष्टः यथा उक्तमेव उत्पादयितारं प्रति अपत्य योगात इत्यत्र द्वितीया व्यक्तिर्वर्तते अन्यथा उपद्युक्ते कार्यभूते इति कर्मणि कृत योग लक्षण षष्ठी अत्र स्यात् अग्रे तावत् यद् भाष्यं वर्तते तस्य च विवक्षितत्वात् तो तस्य च विवक्षितत्वात् इति भाष्य प्रतीका मादाय अत्र कैयटः व्याख्याति सन्यप्यर्था यदा लोके न विवक्षते तदा नाशौ शब्द संस्कार निमित्तं भवति यद्यपि अर्थः तथा वर्तते किन्तु यदा लोके न विवक्षते लोके तस्य अर्थस्य तस्य अर्थ विषये तादृश प्रयोगः कश्चन न भवति चेत् तदा तस्य शब्दस्य सः शब्द तत्र संस्कार निमित्तं न भवति तदा नासौ शब्द संस्कार निमित्तं भवति सः अपत्येन योगस्तु लोके उत्पादयितुः रेव विवक्षितः तत्र एतस्य अपत्यं यथा गर्गस्य अपत्यम् इत्यादि रूपेण यः सम्बन्धः लोके विवक्षितः सः कस्मात् तो कस्य विवक्षितः उत्पादयितुः एव सम्बन्धः तादृशः विवक्षितः पत्येन इति तन्निमित्ते निमित्त अनेक प्रत्ययप्रसङ्गः भवति गर्गस्य गोत्र गर्गस्य गोत्रापत्यं गार्ग्यः गार्ग्यस्य गोत्रापत्यं कः स्यात् तस्य गोत्रापत्यं स्यात् एव रूपेण तत्र अनन्तप्रत्ययाः प्रसङ्गः भवति तद्वारणाय अत्र एतत् सूत्रं वर्तते तन्निमित्त अनेक प्रत्यय प्रसंग इत्यर्थः एकवचनम् एकस्य प्रत्ययस्य प्रतिपादनम् गोत्रे एकः एव प्रत्ययः भवति गोत्र प्रत्यय एकः एव प्रत्ययः भवति तत्र तेनैव सर्वं अर्थात् तत्र गर्गादिभूमे न्याय प्रत्ययः सर्वत्र भवति कश्चन अन्यः प्रत्ययः तत्र न भवति स च एक एव तो यावन्ति अपत्यानि तावतां प्रत्ययानां प्रसङ्गे सति एक एव प्रत्ययः यथा स्यात् एवमर्थम् एतत् सूत्रं वर्तते नियमार्थं गोत्रे च जात्यपेक्षया अत्र एकवचनं वर्तते तेन गोत्रसमुदाये प्रत्ययसमुदायः निवार्यते प्रत्ययसमुदायः तत्र एकः एव प्रत्ययः अत्र प्रश्नः भवति कथं पुनः ज्ञायते उत्पादयिता उत्पादयिता अपत्येन उच्यते उत्पादयिता उत्पादयिता अपत्य प्रत्येकम् उपादयिता अपत्येन विद्यते इति कथं ज्ञायते तत्र उदाहरणेन भाष्यकारः व्याख्याति एवं हि दृश्यते लोके पितामहस्य उपसंगे दारकम् आसीनं कश्चित् पृच्छति कस्यायं दारकः स आह देवदत्तस्य योगदत्तश्च नात्मानम् उत्पादयितारं व्यपदिशति नात्मानम् लोके भवति यथा पितामहः वर्तते तस्य तत्र अङ्के गोद इति हिन्दीभाषायाम् उच्यते
दारकम शिशुम बालकम आसीनम विद्यमानम दृष्ट्वा कश्चित् पृच्छत् अयि भो कस्य अयम् बालकः कस्यम् तारकः कस्यम् शिशुः सः कथयति देवदत्तस्य यज्ञदत्तस्य वा। तो यः तम् बालकम् बालकस्य उत्पादयिता वर्तते तन्नाम व्यपिदिशति न आत्मानं व्यपिदिशति तथा एकमपि अपत्यं पितृमहादिना सर्वेषां संबंधी भवति एकमेव अपत्यं अर्थात एकमेव तत्र अपत्यं तेन पितृ इत्येनापि संबंधः भवति पितामहेनापि संबंधः भवति सर्वेषां संबंधी भवति तथा च अपत्यं प्रभृति गोत्रम् इति एव रूपेण उक्तं वर्त सूत्रकारेण समानाधिकरणे निर्देशः कृतः। तर्हि कथम एवं भवति तदेव अत्र लोकव्यवहारं प्रदेशशास्त्रात् सम्बन्ध लोकव्यवहारे प्रमाणं भवति न अन्यत् किमपि प्रमाणं भवति। तत्र किं भवति यत् कश्चन एकः प्रष्टा भवति एकश्च प्रतिवक्ता भवति प्रश्नः कः भवति उत्पादयित्री विषये प्रश्नः भवति तर्हि प्रश्नप्रतिवचने तत् एव अवधार्यते अर्थात् अपत्रं पौत्रप्रभृति गोत्रं यत् तदेव अत्र आश्रियते सामान्यधिकरणं तु गौण्यम् अत्र आश्रियते अत्र तत् सामान्यधिकरणस्य आवश्यकता नास्ति। प्रश्नः भवति यद् भवान् अत्र प्रतिपादितवान् किं तस्य प्रयोजनम् अत्र वर्तते वा अस्ति मे प्रयोजनमेतत् उच्यते किं तर्हि अर्थात् अस्त्येव तत्र गोत्र तत्र प्रत्ययान्तत्वात् गोत्रे प्रतिषेधः गोत्रे नियतत्वात् अर्थात् प्रत्ययान्तात् गोत्रे प्रतिषेधः वक्तव्यः अर्थात् प्रत्ययान्तात् पुनः गोत्रे कश्चन अन्यः प्रत्ययः न भवति यः प्रत्ययः स एव प्रत्येकं गोत्राणां बोधकं भवति यथा औपगवस्य अपत्यम् औपगवः किं कारणं गोत्रे नियतत्वात् गोत्रे तत्र नियतः भवति गोत्रे हि अयं नियमः क्रियते तेन यश्चासौ यथा जाति कश्च गोत्रे प्रत्ययः प्राप्नोति स एक एव प्राप्नोति कश्च प्राप्नोति यः प्रत्ययान्तात् यः प्रत्ययान्तात् विहितः वर्तते स एव भवति। किं तात्पर्यम् एतस्य विषये अत्र कैयटः प्रतिपादयति तत्र प्रत्ययान्तात् गोत्रप्रतिषेधः गोत्रनियतत्वात् अर्थात् अनन्तरोक्ते प्रयोजनैः मते सूत्रस्य असामर्थ्यात् नापत्यात् इति वक्तव्यम् अपत्यप्रत्ययान्तात् अपत्ये प्रत्ययभावार्थम् अपत्यप्रत्ययान्तात् पुनः अपत्यार्थे प्रत्ययः न भवति एव रूपेण एतदर्थम् एकसूत्रं वर्तते। यदा एको गोत्रे इति गोत्रसं शब्दोपादाने नियमः कृतः भवति तदा अयं प्रसज्य प्रतिषेधः वक्तव्यः यदा तु एकः अपत्ये उच्यते तदा प्रत्ययप्रत्ययान्तात् अपत्ये नैव अपरः प्रत्ययः एवम् अपत्यजातौ एकस्यैव विधानं भवति एको गोत्र इति उच्यमाने अनन्तरापत्यप्रत्ययान्तात् गोत्रे प्रत्ययः भवति तात्पर्यं गोत्रे एकः एव प्रत्ययः अर्थात् यथा गर्गस्य अनन्तरापत्यं गार्गिः भवति गर्गस्य गोत्रापत्यं गार्ग्यः भवति पुनः गार्ग्यस्य गोत्रापत्रं गार्ग्यः पुनः गार्ग्यस्य गोत्रं गार्ग्यः एव भवति तत्र कश्चन अन्यः प्रत्ययः न भवति इति एतस्य तात्पर्यम् एकः एव प्रत्ययः भवति इति ह्य एव उक्तं वर्तते। तात्पर्यं किमस्ति तुल्यजातीयः नियमः भवति भिन्नजातीयः न भवति अतः गोत्रविषये एव अत्र नियमः अनन्तरापत्यविषये युवापत्यविषये अत्र नियमः नास्ति अर्थात् अनन्तरापत्यप्रत्ययान्तात् तत्र गोत्रे प्रत्ययः भवति
एवं गोत्र प्रत्ययांतात् युवापत्ये तत्र प्रत्ययः भवति। किंतु गोत्र गोत्रार्थे यः प्रत्ययः विहितः तस्मात् प्रत्ययांतात् पुनः गोत्र विषये स तादृशः कश्चन प्रत्ययः न भवति, एकः प्रत्ययः भवति इति नियमस्य तात्पर्यं वर्तते। अतएव अत्र उच्यते गोत्र प्रत्यये एव अपरः निवार्यते ततश्च गोत्र प्रत्ययान्तात् अपरः गोत्र प्रत्ययः महाभूत अनन्तरा प्रत्यय अनन्तरापत्य प्रत्ययान्तु गोत्र प्रत्ययः स्यादेव। अथवा यदा उत्पादयिता इव उत् अपत्येन उच्यते न तु पितामहादि तदा एको गोत्रे तच्च नियमार्थम् यदा यदा तदा यदा यतः अनेक प्रत्यय प्रसंगः गोत्राकृतो विवक्षितायां तस्मात् एकः एव नियम्यते अप्रत्ययान्ताद् एव च क्रमेण अपत्य परंपरा विवक्षायां अनेक प्रत्यय प्रसंगात् ततः एव एकाभ्यनुज्ञानद्वारेण अनेक निवारणम् इति एवं रूपेण कथितः एतस्य विषये उक्तवान्। अग्रे तावत् अत्र वार्तिकग्रन्थः वर्तते परमप्रकृतेश्चोत्पत्ति परमप्रकृतेश्चोत्पत्तिर्वक्तव्यः किम् एतस्य तात्पर्यं वर्तते परमप्रकृतेः वक्तव्यः इत्यस्य विचारयामस्तावत् परमप्रकृतेश्चोत्पत्तिर्वक्तव्यः अयोगाद्धि न प्राप्नोति। परम प्रकृति का वर्तते गर्गादि गर्गादिभ्यो यत् गर्गादिगण पठितेभ्यः शब्देभ्यः प्रातिपदिकेभ्यः तत्र ये प्रत्ययः भवति गोत्रार्थ तो गर्गादेरेव परम प्रकृति तत्र गर्गादि अयोगात् उत्पादयितरि अपत्ययुक्ते गर्गस्य पौत्रादिना अपत्यापत्यवत् संबंधाभावात् प्रत्ययो न प्राप्नोति। अर्थात उत्पादयितरि अपत्ययुक्ते या उत्पादयता वर्तते तस्य अपत्ययुक्ते गर्गस्य पौत्रादिना अपत्यापत्यवत् संबंधावत्यापत्यवत् संबंधा तथा न ऐसा प्रत्यय न भवति। यद्यपि गर्गादिभ्यो न्याय इति विधान सामर्थ्या गर्गादिभ्यः गोत्र प्रत्ययः सिद्ध्यन्ति तथापि ये अनादयः अनन्तरापत्ते सावकाशः ते परम प्रकृतेः उपगवादिः उपगवादेः गोत्रे न प्राप्नुवन्ति इति विवक्षितम्। अर्थात् अनन्तरापत्ये प्रत्ययः भवन्ति तेन भवन्ति अत्रोच्यते अत्र कैयटः विचारयति एको गोत्रे इत्येतत् परम प्रकृतेः विध्यर्थः विध्यर्थं भविष्यति। एको गोत्रे इत्येतत् परम प्रकृतेः विध्यर्थं भविष्यति इति नियमस्तरि न प्रकल्पे ततश्च अपत्या अपत्यमालायां प्रत्ययमाला प्रसङ्गस्य ननु परम प्रकृते प्रत्योत्पत्तौ उच्यमानायाम प्रकृति प्रत्यार्थयोः परस्परा परंपरा योगः तदवस्थ एव इति प्रयोगः नैव स्यात् इति कश्चन अत्र प्रश्नं कृतवान्। उच्यते नैष दोषः पारम्परेण संबंध सद्भावात् प्रयोगो भविष्यति परम्परतः संबंध सद्भावात् प्रयोगो भविष्यति साक्ष्य संबंधे तु प्रत्ययचरितार्थत्वात् गौण सम्बन्धरेण उत्पत्तिर्न स्यात् एव रूपेण एतस्य व्याख्यानं कैयटः कृतवान्। अग्रे तावत् विचारः भवति एतयोश्चैव परिहारः एतयोश्चैव परिहारः अर्थात् अनयोरेव अत्र परिहारः करणीयः। कथं परिहारः करणीयः यतो हि आचार्यः अग्रे तत्र कथयिष्यति योनि चान्तरहिते अप्राप्तिरिति। यदा युवापत्यस्य अत्र व्यवधानं भवति तदा प्राप्तिर्न भवति यथा तत्प्रत्ययान्तम् यथा तदेव विकारावयव प्रत्ययान्तं द्वितीयं च तृतीयं च विकारं सङ्ग्राम्यते। यदा गर्गस्य गोत्रानन्तरापत्यं गर्गस्य गोत्रापत्यं गर्गस्य युवापत्यमेव रूपेण तत्र
विकारा अवयव प्रत्ययांत द्वितीय तृतीय च विकारम संक्रामति एवं यहापि तदेव अपत्य प्रत्ययांत द्वितीय तृतीय च अपत्यम संक्रमिष्यति। अतः तत् कथम तस्य वारणं भवेत् इति विषये अत्र भाष्यकार कथे भवेत् सिद्धम् औपगवस्य अपत्यम् औपगवः यत्र स एव अनंत रहते स एव गोत्र औपगवस्य अपत्यम् औपगवः यत्र स एव अनंतरापत्यः इष्यते स एव गोत्र इष्यते। इदं तु खलु न सिद्ध्यति गर्गस्य अपत्यम् गार्ग्यः अत्र हि अनंतरः इष्यते अत्र ही अन्यः अनंतरः इष्यते अन्यः गोत्रे। तात्पर्यं किम्? यथा उपगोः अनंतरापत्यम् औपगवः उपगोः गोत्रापत्यम् औपगवः अत्र एका एव अणप्रत्ययः सर्वत्र इष्यते अनंतरापत्यविषयेऽपि गोत्रापत्यविषये। यत्र तु भिन्नः भिन्नः प्रत्ययः भवति यथा तत्र गर्गशब्दः गर्गस्य अपत्यम् गार्ग्यः इति भवति गर्गस्य गोत्रापत्यम् गार्ग्यः किन्तु गर्गस्य अनन्तरापत्यम् गार्ग्यः इति भवति। अत्र हि अन्यः अनन्तरः इष्यते अन्यः गोत्रः इष्यते अनन्तरापत्यविषये अन्यः प्रत्ययः गोत्रविषये अन्यः प्रत्ययः इत्यर्थः। स्त्रियां च अनियमः स्त्रीलिङ्गे विषये तत्र नियमः भवति स्त्रियां च युवत्यां नियमः न प्राप्नोति औपगवी माणविका नियमादि स्त्री परिदृश्यते नियमात् तत्र स्त्री विषये परिदाशा भवति एव गोत्रे गोत्राद् यूनि अस्त्रियां गोत्रात् गोत्रप्रत्यन्तात् यूनि प्रत्याह भवन्ति किन्तु स्त्रीलिङ्गं विहाय तत्र न भवति। अग्रे तत्र भाष्यकारः अत्र विचारयति भवतु नाम अत्र ये पक्षाः एतद् विषये तत्र उत्थापिताः सन्ति तत्र कः पक्षः अत्र एवं भूतः वर्तते यत्र दोषः वर्तते कश्च एवं भूतः पक्षः यत्र दोषः न कतरस्मिन् पक्षे अयं दोषः इति प्रश्नः। तदा उच्यते उत्पादैतरि अपत्ययुक्ते अत्र दोषः वर्तते उत्पादैतरि तावत् अपत्ययुक्ते न दोषः उत्पादैतरि हि अपत्ययुक्ते न सर्वतः उत्पत्त्या भवितव्यो सर्वदा उत्पत्त्या न भवितव्यो तत्र नियमः न उत्पद्यते असत् नियमे यदा नियमः एव नास्ति तदा दोषः असत् नियमे नैष दोषः सर्वेषु तर्हि अपत्येषु अपत्ये अपत्ये अपत्ययुक्तेषु अयं दोषः सर्वेषु तर्हि अपत्ययुक्तेषु यदा सर्वे तत्र अपत्ययुक्ताः स्युः तदा दोषः भवति सर्वेषु तर्हि अपत्ययुक्तेषु सर्वतः उत्पत्त्या भवितव्यं तत्र नियमः तत्र सिद्धः भवति सति च नियमे एष दोषः वर्तते एवं रूपेण भाष्यकारेण व्याख्यातम्। एतस्य व्याख्यानं कैयटः विदधाति भाष्यग्रन्थे येन उद्भावितः दोषः तदीयः अयं न प्रश्नः येन दोषः उद्भावितः तस्य विषयं प्रश्नः नास्ति कथं विरोधः किं तर्हि पक्षविभागदर्शनेन भाष्यकारः अनन्तरोक्तमेव अर्थं प्रश्नपूर्वं विवृणोति अर्थात् पक्षविभागदर्शने तु एकः पक्षः वर्तते अनन्तरापत्यस्य अपरः पक्षः वर्तते गोत्रापत्यस्य तत्र पक्षविभागदर्शनेन भाष्यकार अनन्तरोक्तमेव अर्थं प्रश्नपूर्वकम् अत्र तस्य विवरणं प्रस्तौति उत्पादयितरि तावत् इति कथनेन तत्र उत्पादयितर अपत्ययुक्तेन दोषः अत्र अनियमः इति यदुक्तं तत्र वाक्छलम् उद्भाव्य अनियमः इति यत् कथितं वर्तते तत् सामान्य कथितं नास्ति अत्र वाक्छलम् उद्भाव्यते उत्पादयितुः एव अपत्येन योगः नान्यस्य उत्पादयितुः एव अपत्येन योगः भवति कस्यचित् अन्यस्य न भवति तस्मिंश विवक्षे एकस्या एव प्रकृतेः एकः एव प्रत्ययः प्राप्नोति न तु अनेकः
अनेकः तदा सूत्रद्वयं नैव नियमार्थम् एकमेव सूत्रं नियमार्थं भवति किं तर्हि अपरं विध्यर्थं भवति विध्यर्थमिति किमुच्यते स्त्रियां च अनियमः उच्यते प्रत्ययमाला प्रसंगदोषस्तु गोत्र प्रत्यय गोत्र लक्षण प्रत्यया प्रसंगदोषस्य स्थितः एव तत्र एव अग्रे तत्र सर्वेश्वरीय प्रत्यय सर्वथा उत्पत्त्या भवितव्यम् इत्युक्तमस्ति अर्थात् वक्षमाणेन सर्वे अपत्येन युज्यन्ते इति पक्षोपपत्ति पक्षस्य सिद्धिर्भवति एवं भूतः विचारः दुर्भाष्यकारेण उपस्थापितः अग्रे तावत् पुनः विचारः प्रवर्तते उत्पादयितरि च अपत्ययुक्ते स्त्रिया युवत्या अविधानं न प्राप्नोति उत्पादयितरि यदा अपत्ययुक्ते सति स्त्रिया युवत्या तत्र अभिधानं न प्राप्नोति किं कारणं गोत्रसंज्ञां युवसंज्ञा बाधते गोत्रसंज्ञां युवसंज्ञां बाधते गोत्रात् यूनि च अस्त्रियां प्रत्ययः विधीयते गोत्रप्रत्ययान्तात् युवापत्ये स्त्रीलिङ्ग भिन्नः यः शब्दः वर्तते तस्मात् तत्र प्रत्ययविधानं भवति अन्यस्य न भवति यूनिचान्तरिते अप्राप्ति यदा तत्र यूनिचान्तरहिते नियमस्य अप्राप्ति यदा युवापत्यं नास्ति तदा नियमस्य तत्र प्राप्तिः एव न भवति गार्ग्याणस्य अपत्यम् इत्यत्र विषये तत्र दोषः नास्ति अत्रापि तत्र प्रश्नवत् कथस्मिन् पक्षे अयं दोषः उच्यते सर्वेषु अपत्ययुक्तेषु अत्र दोषः भवति सर्वेषु अपत्ययुक्तेषु तावन्न दोषः इत्युक्ते सर्वेषु अपत्ययुक्तेषु सर्वतः उत्पत्त्या भवितव्यं तत्र नियमः उपपन्नः भवति सत् नियमे नैष दोषः यदा नियमः कृत्वा तदा दोषः न भवति उत्पादयितरि तर्हि अपत्ययुक्ते अयं दोषः उत्पादयितरि अपत्ययुक्ते परं प्रकृतेः अनन्तरात् गोत्राच्च अयोगात् न प्राप्नोति तस्य सम्बन्धः भवति तत्र न प्राप्नोति यूनश्चापि न प्राप्नोति किं कारणं गोत्रात् इति नियमे अर्थात् गोत्रे एव एकः प्रत्ययः भवति अत्र अन्यस्मिन् विषये न भवति इति तस्य नियमः जायते अग्रे तावत् पुनः अपि एकः पक्षः अत्र उद्भाव्यते सन्तु तर्हि सर्वे अपत्ययुक्ताः ये प्रत्ययः सर्वे अपत्ययुक्ताः भवन्तु तत्र प्रश्नः भवति कथं पुनर्ज्ञायते सर्वे अपत्ययुक्ताः प्रत्ययः भवन्तु उच्यते एवं हि याज्ञिका पठन्ति दश पुरुषा नूकं यस्य गृहे शूद्रा न विद्येरन् स सोमं पिबेत् अर्थात् यः एवं भूतः कश्चन जनः वर्तते यत्र दश पुरुषाः पूर्वजाः ये सन्ति तेषां गृहे शूद्रा न विद्येरन् शूद्रः न स्युः स एव सोमं पिबेत् अन्यः न पिबेत् यदि सर्वेपि सर्वे अपत्ययुक्ताः भवन्ति तत एतदुत्पन्नं भवति यतोहि तत्र प्रश्नः भवति यत् शूद्रा न विद्येत अर्थात् शूद्रा स्त्री तत्र नास्ति अर्थात् विवाहिता शूद्रा यतोहि तत्र एवमपि कश्चन तत्र निर्देशः प्राप्यते यद् ब्राह्मणः क्षत्रियकन्यां वैश्यकन्यां शूद्रकन्यामपि उद्वाहुतुम् अर्हति उद्वोढुम् अर्हति किन्तु तत्र तस्य गृहे तस्य स्थिताः ये जनाः सन्ति ते सोपानस्य अधिकारिणः न भवितुम् अर्हन्ति यस्य च विवाहिता स्त्री केवलं ब्राह्मणी भवति स एव सोपाने अधिकारं प्राप्नोति इत्येव उक्तम् वर्तते यत् दशपुरुषानुकम् अर्थात् पूर्वजेषु ये दश सन्ति दशपूर्वान् दशापरान् तं विहाय ये अन्ये दश जनाः ये सन्ति पूर्वजाः ये तत्र शूद्रा न विद्येरन् ये शीघ्रं स एव सोमं पिबेत् यदि सर्वे अपत्ययुक्ताः भवन्ति तदा एतत् उत्पन्नं भवति एव रूपेण कथं यदुक्तं पितामहसूतसङ्गे दारकम् आसीनं कश्चित् कस्यां स अह देवदत्तस्य दत्तस्य वै उद्वाद उत्पादयितारं व्यपदिशति न आत्मानम् इति कथम् उच्यते उत्पत्तिस्तस्य विवक्षे एतस्य धारकस्य उत्पत्ति कस्मात् जाता इति विषये तत्र तादृशः प्रश्नः वर्तते अत एव तादृशम् उक्तं तत्र वर्तते उत्पत्ति तस्य विवक्षिता
सर्वेषां इदं न अपत्यं देवदत्तस्य देवदत्तस्य तु अस्य उत्पादयिता देवदत्तस्तु अस्य उत्पादयिता अर्थात एतस्य तारकस्य उत्पादयिता पिता देवदत्तः वर्तते कश्चन अन्यः न वर्तते अर्थात यदि गर्गस्य पौत्र प्रति सर्वेषां गर्ग गार्गी गार्ग्याणाम् अपत्यं भवति तदा गार्गी गार्ग्याभ्याम प्रत्यय मा भूत गर्ग शब्दादेव स्यात् एवमर्थम एको गोत्र सूत्रम कृतम इत्थम अत्र विवेचनम अग्रेपि भूयान विचार अत्र वर्तते समभावात् अत्रैव विरम्यते अग्रे तावत् एतस्मिन् विषये पुनः विचारः भविष्यति सर्वेभ्यो नमः जयतु संस्कृतम् जयतु भारतम्।